विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजो व्ययः पूतो दक्षोऽध्यक्षो द्विजप्रियः अग्निगर्भच्छिदिन्द्रश्रीप्रदो वाणीप्रदो व्ययः सर्वसिद्धिप्रदः शर्वतनयः शर्वरीप्रियः सर्वात्मकः सृष्टिकर्ता देवो नीकार्चितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः। द्वैमात्रयो मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुर्शक्तिसंयुतः लम्बोदरः शूर्पकर्णो हरिर्ब्रह्मविदुत्तमः कालो ग्रहपतिः कामी सोमसूर्याग्निलोचनः पासाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकल्मषः स्वयं सिद्धः सिद्धार्चितपदाम्बुजः बीजपूरफलासक्तो वरदः शाश्वतः कृती द्विजप्रियो वीतभयो गदी चक्रीक्षुचापधृत् श्रीदोज उत्पलकरः श्रीपतिस्तुतिहर्षितः कुलाद्रिभेता जटिलः कलिकल्मषनाशनः चन्द्रचूडामणिः कान्तः पापहारी समाहितः आश्रितश्रीकरः सौम्ये भक्तवाञ्छितदायकः शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठो विबुधेश्वरः रमार्चितो विधिर्नागराजयज्ञोपवीतवान् स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियः परः स्थूलतुण्डोऽग्रणीर्धीरो वागीशः सिद्धिदायकः दूर्वाबिल्वप्रियो व्यक्तमूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्गखेलनोत्सुकमानसः स्वलावण्य सुधासारजितमन्मथविग्रहः समस्तजगदाधारो मायामूषकवाहनः हृष्टः तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नाम्ना विघ्नेश्वरं विभुम्। तुष्टाव शङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः। यः पूजयेदनेनैव भक्त्या सिद्धिविनायकम्। दूर्वादलैः बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामानवाप्नोति सर्वविघ्नैः प्रमुच्यते। इति श्रीभविष्योत्तरपुराणे श्रीविघ्नेश्वर अष्टोत्तर शतनामस्तोत्रम्। विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजो व्ययः पूतो दक्षोऽध्यक्षो द्विजप्रियः अग्निगर्भच्छिदिन्द्रश्रीप्रदो वाणीप्रदो व्ययः सर्वसिद्धिप्रदः शर्वतनयः शर्वरीप्रियः सर्वात्मकः सृष्टिकर्ता देवो नीकार्चितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः। द्वैमात्रयो मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुर्शक्तिसंयुतः लम्बोदरः शूर्पकर्णो हरिर्ब्रह्मविदुत्तमः कालो ग्रहपतिः कामी सोमसूर्याग्निलोचनः पासाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकल्मषः स्वयं सिद्धः सिद्धार्चितपदाम्बुजः बीजपूरफलासक्तो वरदः शाश्वतः कृती द्विजप्रियो वीतभयो गदी चक्रीक्षुचापधृत् श्रीदोज उत्पलकरः श्रीपतिस्तुतिहर्षितः कुलाद्रिभेता जटिलः कलिकल्मषनाशनः चन्द्रचूडामणिः कान्तः पापहारी समाहितः आश्रितश्रीकरः सौम्ये भक्तवाञ्छितदायकः शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठो विबुधेश्वरः रमार्चितो विधिर्नागराजयज्ञोपवीतवान् स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियः परः स्थूलतुण्डोऽग्रणीर्धीरो वागीशः सिद्धिदायकः दूर्वाबिल्वप्रियो व्यक्तमोङ्कारः। मूर्तिरद्भुतमूर्तिमान्। शैलेन्द्रतनुजोत्सङ्गखेलनोत्सुकमानसः। स्वलावण्य सुधासारजितमन्मथविग्रहः। समस्तजगदाधारो मायामूषकवाहनः। हृष्टः तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः। अष्टोत्तरशतेनैवं नाम्ना विघ्नेश्वरं विभुम्। तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः। यः पूजयेदनेनैव भक्त्या सिद्धिविनायकम्। दूर्वादलैः बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामानवाप्नोति सर्वविघ्नैः प्रमुच्यते। इति श्रीभविष्योत्तरपुराणे श्रीविघ्नेश्वर अष्टोत्तर शतनामस्तोत्रम्। विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः। स्कन्दाग्रजो व्ययः पूतो दक्षोऽध्यक्षो द्विजप्रियः। अग्निगर्भच्छिदिन्द्रश्रीप्रदो वाणीप्रदो व्ययः। सर्वसिद्धिप्रदः शर्वतनयः शर्वरीप्रियः। सर्वात्मकः सृष्टिकर्ता देवो नेकार्चितः शिवः। शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः। द्वैमात्रयो मुनिस्तुत्यो भक्तविघ्नविनाशनः। एकदन्तश्चतुर्बाहुश्चतुर्शक्तिसंयुतः। लम्बोदरः शूर्पकर्णो हरिर्ब्रह्मविदुत्तमः। कालो ग्रहपतिः कामी सोमसूर्याग्निलोचनः। पासाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः। अकल्मषस्वयं सिद्धः सिद्धार्चितपदाम्बुजः। बीजपूरफलासक्तो वरदः शाश्वतः कृती। द्विजप्रियो वीतभयो गदी चक्रीक्षुचापधृत्। श्रीदोज उत्पलकरः श्रीपतिस्तुतिहर्षितः। कुलाद्रिभेता जटिलः कलिकल्मषनाशनः। चन्द्रचूडामणिः कान्तः पापहारी समाहितः। अश्रितश्रीकरः सौम्ये भक्तवाञ्छितदायकः। शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः। विवर्जितः। प्रमत्तदैत्यभयदः श्रीकण्ठो विबुधेश्वरः। रमार्चितो विधिर्नागराजयज्ञोपवीतवान्। स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियः परः। स्थूलतुण्डोऽग्रणीर्धीरो वागीश सिद्धिदायकः। दूर्वाबिल्वप्रियो व्यक्तमूर्तिरद्भुतमूर्तिमान्। शैलेन्द्रतनुजोत्सङ्गखेलनोत्सुकमानसः। स्वलावण्य सुधासारजितमन्मथ विग्रहः। समस्तजगदाधारो मायामूषकवाहनः। हृष्टः तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः। अष्टोत्तरशतेनैवं नाम्ना विघ्नेश्वरं विभुम्। तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः। यः पूजयेदनेनैव भक्त्या सिद्धिविनायकम्। दूर्वादलैः बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामानवाप्नोति सर्वविघ्नैः प्रमुच्यते। इति श्रीभविष्योत्तरपुराणे श्रीविघ्नेश्वर अष्टोत्तर शतनामस्तोत्रम्। विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः। स्कन्दाग्रजो व्ययः पूतो दक्षोऽध्यक्षो द्विजप्रियः। अग्निगर्भच्छिदिन्द्रश्रीप्रदो वाणीप्रदो व्ययः। सर्वसिद्धिप्रदः शर्वतनयः शर्वरीप्रियः। सर्वात्मकः सृष्टिकर्ता देवो नीकार्चितः शिवः। शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः। द्वैमात्रयो मुनिस्तुत्यो भक्तविघ्नविनाशनः। एकदन्तश्चतुर्बाहुश्चतुर्शक्तिसंयुतः। लम्बोदरः शूर्पकर्णो हरिर्ब्रह्मविदुत्तमः। कालोग्रहपतिः कामी सोमसूर्याग्निलोचनः। पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः। अकल्मषस्वयं सिद्धः सिद्धार्चितपदाम्बुजः। बीजपूरफलासक्तो वरदः शाश्वतः कृती। द्विजप्रियो वीतभयो गदी चक्रीक्षुचापधृत्। श्रीदोज उत्पलकरः श्रीपतिस्तुतिहर्षितः कुलाद्रिभेत्ता जटिलः कलिकल्मषनाशनः। चन्द्रचूडामणिः कान्तः पापहारी समाहितः आश्रितश्रीकरः सौम्ये भक्तवाञ्छितदायकः। शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः। प्रमत्तदैत्यभयदः श्रीकण्ठो विबुधेश्वरः रमार्चितो विधिर्नागराजयज्ञोपवीतवान्। स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियः परः स्थूलतुण्डोऽग्रणीर्धीरो वागीश सिद्धिदायकः। दूर्वाबिल्वप्रियो व्यक्तमूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्गखेलनोत्सुकमानसः। स्वलावण्य सुधासारजितमन्मथविग्रहः समस्तजगदाधारो मायामूषकवाहनः। हृष्टः तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नाम्ना विघ्नेश्वरं विभुम्। तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः यः पूजयेदनेनैव भक्त्या सिद्धिविनायकम्। दूर्वादलैः बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामानवाप्नोति सर्वविघ्नैः प्रमुच्यते। इति श्रीभविष्योत्तरपुराणे श्रीविघ्नेश्वर अष्टोत्तर शतनामस्तोत्रम्। विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजो व्ययः पूतो दक्षोऽध्यक्षो द्विजप्रियः अग्निगर्भच्छिदिन्द्रश्रीप्रदो वाणीप्रदो व्ययः सर्वसिद्धिप्रदः शर्वतनयः शर्वरीप्रियः सर्वात्मकसृष्टिकर्ता देवो नीकार्चितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः। द्वैमात्रयो मुनिस्तुत्यो भक्तविघ्नविनाशनः। एकदन्तश्चतुर्बाहुश्चतुर्शक्तिसंयुतः। लम्बोदरः शूर्पकर्णो हरिर्ब्रह्मविदुत्तमः। कालो ग्रहपतिः कामी सोमसूर्याग्निलोचनः। पासाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः। अकल्मषः स्वयं सिद्धः सिद्धार्चितपदाम्बुजः। बीजपूरफलासक्तो वरदः शाश्वतः कृती। द्विजप्रियो वीतभयो गदी चक्रीक्षुचापधृत्। श्रीदोज उत्पलकरः श्रीपतिस्तुतिहर्षितः। कुलाद्रिभेता जटिलः कलिकल्मषनाशनः। चन्द्रचूडामणिः कान्तः पापहारी समाहितः। अश्रितश्रीकरः सौम्ये भक्तवाञ्छितदायकः। शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः। ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः। प्रमत्तदैत्यभयदः श्रीकण्ठो विबुधेश्वरः। रमार्चितो विधिर्नागराजयज्ञोपवी।